अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधा। अहिंसा समता तुष्टिः तपः दानं यशः अयशः भवन्ति भावाः भूतानां मत्तः एव पृथक् विधाः। अहिंसा समता तुष्टिः अहिंसा समता तुष्टिः तपोदानै यशो यशः तपोदानै यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः अहिंसा समता तुष्टिस्तपोदानै यशो यशः अहिंसा समता तुष्टिस्तपोदानै यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः। अहिंसा समता तुष्टिस्तपोदानै यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः। अहिंसा समता तुष्टिस्तपोदानै यशो यशः भवन्ति भावा